अवत्वामववक्तारमवश्रोतारमवदातारमवधातारम् अवधातारमवनुचन्मवशिष्यम् अवपश्चादवपुरस्तादवतरतव दक्षिणातव चोर्ध्वातव सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्तं चिन्मय त्वम् आनन्दमयस्तं ब्रह्मय त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमय विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्ततिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रतीयति। तं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रियातीतम् अवस्थात्रियातीतं देहत्रियातीतं कालत्रियातीतं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रियात्मकतं योगिनो ध्यायन्ति नित्यं। तं ब्रह्मा तं विष्णु तं रुद्रास्तं इन्द्रास्तं अग्नितं वायुतं सूर्यातं चन्द्रमास्तं ब्रह्म भूरभुवस्वरं गणादीन् पुरमचार्य वर्णादिस्तदनन्तरं अनुस्वार परतरार्धेन्दुलसितं तारेण रुद्धमेतत् मनुस्वरूपं गकार पूर्वरूपमकार मध्यम रूपम अनुस्वार चान्त्यरूपं बिन्दु रुद्धरूपं नाद सन्धानं संविदा सन्धि शैषा गणेश विद्या गणकरोसि निचरोद गायत्री छन्द गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुरस्तं पाशमङ्कुशधारिणं हृदं च वरदमस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरम् आविर्भूतं च सृष्ट्यादौ प्रकृते प्रसाद परम एवं ध्यायति नित्यं स योग योगिनां वर। नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्री वरदमूर्तये नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरद सर्वजनमेव समानाय स्वाहा। ઓમ ભૂરભ સ્વ। હવે ઠાકોરજી ઉપર ધરાવજો। ઓમ ભૂરભ સ્વ। ઓમ સહસ્રશી રેખા પુરુષ સહસ્રાક્ષ સહસ્રપાદ સ ભૂમિઘુ સર્વત પ્રતવાદ્યતિષ્ઠત સાંગુલમ પુરુષ એવેદ ઘુ સર્વં જદ્ભૂतं જસ્ય ભાવ્યમ ઉતામૃતત્વશેષાનો જદન્યેનાતિરોહતિ એતાવાનસ્ય મહિમાતો જ્યાಯಾಂશ્ચ પુરુષાપાદોસ્ય વિશ્વા ભૂતાનિ ત્રિપાદસ્યામૃतं દિવિ ત્રિપાર્દુર્ધ્વઉદેત પુરુષાપાદોસ્યેહ ભવत् પુનઃ તતો વિખવન વ્યગ્રામશાસના નસને અભિ તતો વિરાટ જાયત વિરાજો અધિપુરુષ સજાતો અતિરિચત પશ્ચાત ભૂમિમથો પુરા તસ્માજ્ઞા સર્વહુતા સંભ્રતમ પ્રગદાજ્યમ પશુસ્તાં ચક્રે વાયવ્યાનારણ્યા ગ્રામ્યાશ્ચ જે તસ્માજ્ઞા સર્વહુતા રે ચ સામાની જગ્નિરે છંદા ઘુસી જગ્નિરે તસ્માજ્યજુ તસ્માદ જાયત તસ્માદ દસ્વા જાયંત જે કે ચો ભયા દતઃ ગાવો અજગ્નિરે તસ્માत् તસ્માत् જાતા જાવયા તમ જગ્નંબરેખि પ્રોક્ષन् પુરુષં તેન દેવાય જંતસાધ્યા રેખયશ્ચ જે જત્પુરુખં વ્યદધુ કતિથા વ્યકલ્પયନ୍ନ મુખં કિમસ્યાસીत् કિં બાહુ કિમુરૂપાદા ઉચ્યेते બ્રાહ્મણોऽस्य મુખમાસીत् બાહુરાજન્યः કૃતः ઊરુ તદસ્ય જદ્વૈસ્ય પદ્ભ્યાઘુશૂદ્રો અજાયત ચંદ્રમા મનસો જાત ચક્ષોः સૂરજો ત્રાદ્વાયુશ્ચ પ્રાણશ્ચ મુખાદગ્નિરજાયત નાભ્યાસીદંતરિક્ષઘ્ શેષણોર્દ્યોः સમવર્તત પદ્ભ્યાં તથા લોકાન કલ્પયନ୍ନ જત્પુરુષેણ વિખાદેવા જગ્નમતન્વત વસંતોસ્યાસि।